श्रीगुरुभ्यो नमः हरिः ओम् आगवार्थं तु देवानाङ्गमनार्थं दुरक्षतां गुरुघण्टारं देवताह्वानलाञ्छनम् एष रक्षोहर श्रीमान्तर्वासरविनाशनः अनेन घण्टामभ्यर्थमार्जयेत्तां मनोहरं देहो देवालयः प्रोक्तो देवो देवस्नाशवः यजैरज्ञानमाल्यं सोऽहं भावेन पूजयेत् उत्तप्तोज्ज्वलकाञ्जनेर्रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवित्तिका विलसते स्तम्भैश्च हैमैश्वैः द्वारैश्चामररत्नाजघटिते शोभाभिः पण्डितैः रत्नान्यैरवचित्रशङ्खफलैः प्रोद्भासते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्डपैश्रेष्ठसोपानकैः नानारत्नविनिमितैश्चकलैरत्नन्दशोभापकं माणिक्योज्ज्वलदीपदीप्तिरजते लक्ष्मीविलासात्मनं ध्यायेन्मण्टपमर्तनेषु कलशैः एवविधं साधकः ओं ह्रीं परमात्माद्युषेरगुरुवार्मुर्यक्रमेण स्वगुरुवादाम्बुजं यावत्तात् प्रणोमि आसं तस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आधारशक्तिमलासनाय नमः पृथ्वीत्वया धृता लोका देवीत्वमष्टुना धृता तथा नयमान् देवी पवित्रं गुरुडासनं कूर्मासनाय नमः अपसर्पन्दुते भूता ये भूता भूमि संस्थितास्तेन महाकाया कल्पान्ततः नोपमाधातोर्हसे अपद्या सर्वे ते भूमिभारकर्मसमारभे ओं क्षं रं लं यं अस्त्राय भट ओं गुंगुरुभ्यो नमः गङ्गणपतैर्मातुं दुर्गाजीमाक्षं क्षेत्रपालान्वसं सरस्वतीर्मामं परमात्मने नमः प्रणवस्य परब्रह्मर्षिः गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामि विनियोगः ओं भूः भुवः ओं सुवहं वः ओं जनहं तपः ओं सत्यम् ओमापो ज्योतिर्हों ब्रह्मभूर्भुवस्वरों ओं नमो नारायणाय गङ्गाद्या सर्वतीर्थाः सन्निहिताः सन्तोषे गङ्गे श्रीभागीरथे तच्छंयोरावृणीमहे गातुं यज्ञाजा गातुं यज्ञमर्यरीवे स्वस्तिरस्मानुषेभ्यः ऊर्ध्वन्निगातुभयशरं शन्नोऽस्तु द्विपदे ऐशन्यपदे ओं शान्तिः आत्मशरीरशुद्धिस्तु कलशार्चनं करिष्ये गंगे च यमुने चैव गोदावरी सरस्वतीं वरे सिन्धुकावेरे जलयस्मिन् सन्निधिं कुरु कलशदेवताभ्योर्माध्यान आवाहनादि षोडशोपचारपूजा समर्पयामि शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे सुमुखश्चैकरन्तश्चाकपिलो गजकर्णकः लम्बोदश्च विगडो विघ्नादोगणाधिपः धूम्रके दुर्गणाध्यक्षः फालचन्द्रो विदानरः द्वादशीतानि नामानि स्फुटयितुं विद्यारम्भे विवाहे प्रवेशकमेतथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य जायते ॐ गणानां त्वा गणपतिं भवामहे कविं कवीरमुपमश्रवस्त्रं ज्येष्ठदानं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नुरितसीरसादनं श्रीविघ्नेश्वराय नमः प्रार्थनां समर्पयामि क्षेत्रस्य वदनावयगं हितेने विनामसे यामश्रुम्बोषयत्नासुरो वृणातीर्षे क्षेत्रमालाय नमः वास्तोष्पदे प्रतिजानीह्यस्मान् स्वामीशो नमीवो भवानः यत्त्वेमहे प्रतिदन्नो जुरस्पशन्न एधिद्विपदे चतुष्पदे वास्तोष्पदये नमः गणपतिक्षेत्रमालवास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि ॐ सुमुखश्चैकरन्तश्च कपिलो गजकर्णकः लम्बोदरष्टविकटो विघ्नादोगणाधिपः धूम्रके दुर्गणाध्यक्षः फालचन्द्रो गजाननः द्वादशैतानि नामानि स्फुटेषु विद्यारम्भे विवाहेषु प्रवेशे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे ॐ स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महावरुणस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतः खण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनषकवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवादि षष्ठिसंवत्सराणां मध्ये क्रोधिनामसंवत्सरस्य दक्षिणाजने वर्षऋतौ श्रावणमासे शुक्लपक्षे अद्य चतुर्थ्यायां तिथौ वासरस्तु बृहस्पतिवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ मेघन्नामधेयस्य पूर्वा फल्गुनी नक्षत्रे जातस्य चैत्र VR नामधेयस्य अश्विनी नक्षत्रे जातायाः प्रकाश GT नामधेयस्य आश्लेषा नक्षत्रे जातस्य आर्यन चेतन कुमार नामधेयस्य पूर्वा भाद्रा नक्षत्रे कुम्भराशो जातस्य जडे शंकर स्वामी नामधेयस्य उत्तराषाढ़ा नक्षत्रे जातस्य रेवंत BP नामधेयस्य स्वाति नक्षत्रे जातस्य दीपानां याः उत्तराभाद्रा नक्षत्रे जातायाः सुनीतानां याः पूर्वाभाद्रा नक्षत्रे जातायाः योहित नामधेयस्य मूला नक्षत्रे धनुराशो जातस्य नागम्मानां याः अनुराधा नक्षत्रे वृश्चिकराशो जातस्य केएस नागेश नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशो जातस्य विनय नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य मंजुनाथ दलमायी नामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिकराशो जातस्य
वेदावती नाम्न्याः वृषणानक्षत्रे जातस्य मल्लिकार्जुननामधेयस्य हस्तानक्षत्रे जातस्य लिङ्गराजनामधेयस्य वृषणनक्षत्रे मेषराशौ जातस्य विजयलक्ष्मी सी पाटील नामधेयस्य आश्लेषानक्षत्रे जातायाः कीर्ति एम नामधेयस्य आर्द्रानक्षत्रे जातायाः विनोद रामचंद्र बंडिवड्डर नामधेयस्य रोहिणी नक्षत्रे जातस्य महेश नामधेयस्य मूला नक्षत्रे धनुराशौ जातस्य वेंकटेश नामधेयस्य कृत्तिका नक्षत्रे जातस्य बसय्य मल्लय्य हिरेमठ नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य चिन्मयी नाम्याः रेवती नक्षत्रे जातायाः मणिकंठ नामधेयस्य रोहिणी नक्षत्रे वृषभराशौ जातायाः सुनील कुमार नामधेयस्य श्रवणा नक्षत्रे मकरराशौ जातस्य चिक्क केम्पेगौड नामधेयस्य रोहिणी नक्षत्रे जातस्य स्वाति पाटील नामधेयस्य स्वाति नक्षत्रे तुलाराशौ जातस्य सुनीता बी नामधेयस्य कृत्तिका नक्षत्रे जातायाः रुद्रस्वामी नामधेयस्य स्वाति नक्षत्रे तुलाराशौ जातस्य ओंकारं नाम्न्याः अश्विनी नक्षत्रे जातायाः श्वेता जी नामधेयस्य श्रवणा नक्षत्रे जातायाः सात्विक अशोक देवांग नामधेयस्य शतभिषा नक्षत्रे कुंभराशौ जातायाः नेत्रा नाम्न्याः अनुराधा नक्षत्रे जातायाः बसवराज नामधेयस्य रोहिणी नक्षत्रे जातस्य वेंकटेश नामधेयस्य मृगशिरा नक्षत्रे वृषभराशौ जातस्य हेमंत कुमार नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य जगदीश नामधेयस्य अश्विनी नक्षत्रे जातस्य हर्षवर्धन नामधेयस्य पुष्या नक्षत्रे जातस्य अप्पय्य यादव नामधेयस्य अश्विनी नक्षत्रे जातायाः अश्वत्थ नामधेयस्य आश्लेषा नक्षत्रे जातस्य भवानी शंकर कुलकर्णी नामधेयस्य दृष्टा नक्षत्रे जातायाः रविकुमार नामधेयस्य चित्ता नक्षत्रे जातस्य चरित मौर्या नामधेयस्य अश्विनी नक्षत्रे जातस्य ज्योति पडिगेर नामधेयस्य रेवती नक्षत्रे जातस्य रमेश मलियप्प कुंभार नामधेयस्य चित्ता नक्षत्रे तुलाराशौ जातस्य इश्विका नाम्न्याः कृत्तिका नक्षत्रे जातायाः विनय नामधेयस्य उत्तराषाढा नक्षत्रे मकरराशौ जातस्य चिरस्वी नाम्न्याः चित्ता नक्षत्रे तुलाराशौ जातस्य राजेश कर्ण नामधेयस्य चित्ता नक्षत्रे तुलाराशौ जातस्य शिवल्ली राडर नामधेयस्य पुष्या नक्षत्रे जातस्य अनिल कुमार नामधेयस्य देवराज नामधेयस्य रेवती नक्षत्रे जातस्य रमेश नामधेयस्य शतभिषा नक्षत्रे कुंभराशौ जातस्य रविकुमार नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य जयश्री नाम्न्याः धनिष्ठा नक्षत्रे जातायाः वरुण नामधेयस्य स्वाति नक्षत्रे जातस्य गानवी सिंधे नाम्न्याः धनिष्ठा नक्षत्रे मकरराशौ जातायाः शशिधर नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य कृष्ण नामधेयस्य मृगशिरा नक्षत्रे वृषभराशौ जातस्य शशिधर नामधेयस्य श्रवणा नक्षत्रे मकरराशौ जातस्य गणेश नामधेयस्य वरुणी नक्षत्रे मेषराशौ जातस्य भानुप्रकाश नामधेयस्य पूर्वाषाढा नक्षत्रे धनुराशौ जातस्य सिद्धप्प परीक्षे नाम्न्याः आर्द्रा नक्षत्रे मिथुनराशौ जातस्य वीरेश कल्लय हिरेमठ नामधेयस्य धनिष्ठा नक्षत्रे जातस्य बंगाराचार नामधेयस्य पूर्वाभाद्रा नक्षत्रे कुंभराशौ जातस्य वरलक्ष्मी नाम्न्याः उत्तराषाढा नक्षत्रे मकरराशौ जातायाः नागेश नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशौ जातस्य मीना लोकनाथ नामधेयस्य मघा नक्षत्रे सिंहराशौ जातायाः सुनील भागण्ड नवर नामधेयस्य अश्विनी नक्षत्रे जातस्य यशवंत नामधेयस्य स्वाति नक्षत्रे तुलाराशौ जातस्य लोकनाथ नामधेयस्य भरणी नक्षत्रे मेषराशौ जातस्य गणेश नामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिकराशौ जातस्य यल्लप्प हडपद नामधेयस्य पुनसो नक्षत्रे मिथुनराशौ जातस्य वीरभद्रय्य नामधेयस्य रोहिणी नक्षत्रे वृषभराशौ जातस्य राघवेन्द्र नामधेयस्य उत्तराभाद्रा नक्षत्रे मीनराशौ जातस्य जगदीश नामधेयस्य उत्तराषाढा नक्षत्रे मकरराशौ जातस्य शिवशंकर देसाई नामधेयस्य श्रवणा नक्षत्रे जातस्य मनु नामधेयस्य आश्लेषा नक्षत्रे कर्काटकराशौ जातस्य रोहिदास मंजप्पनायक नामधेयस्य स्वाति नक्षत्रे तुलाराशौ जातस्य सिद्धलिंग आराध्य पार्वतम्मा नाम्न्याः हस्ता नक्षत्रे कन्याराशौ जातायाः उमादेवी नाम्न्याः कृत्तिका नक्षत्रे जातायाः ममता नाम्न्याः रोहिणी नक्षत्रे जातायाः स्वरूप नामधेयस्य श्रवणा नक्षत्रे मकरराशौ जातस्य महादेव नामधेयस्य उत्तराभाद्रा नक्षत्रे मीनराशौ जातस्य रमेश नामधेयस्य चित्ता नक्षत्रे तुलाराशौ जातस्य राजशेखर नामधेयस्य चित्ता नक्षत्रे तुलाराशौ जातस्य शोभा नाम्न्याः श्रवणा नक्षत्रे मकरराशौ जातायाः भवित् नामधेयस्य मूला नक्षत्रे धनुराशौ जातस्य सुमित्रा मिथुन नामधेयस्य शतभिषा नक्षत्रे कुंभराशौ जातस्य रेश्मा चरोडि नामधेयस्य अश्विनी नक्षत्रे मेषराशौ जातस्य गुरुस्वामी नामधेयस्य स्वाति नक्षत्रे तुलाराशौ जातस्य नागराज शिवकांत हुच्चप्पनवर नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य चैत्रा नाम्न्याः अश्विनी नक्षत्रे मेषराशौ जातस्य पुनीत नामधेयस्य चित्ता नक्षत्रे तुलाराशौ जातस्य चंद्रशेखर नामधेयस्य अश्विनी नक्षत्रे मेषराशौ जातस्य हनुमंत गंगवल्ली नामधेयस्य अश्विनी नक्षत्रे मेषराश अनुराधा नक्षत्रे वृश्चिकराशौ जातस्य आनंद राजशेखर हिरेमठ नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य लोकेश नामधेयस्य भरणी नक्षत्रे मेषराशौ जातस्य नवीन कुमार नामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिकराशौ जातस्य रवीशा नामधेयस्य
पुनसो नक्षत्रे मिथुनराशिनाथस्य जयश्री आर्नामधेयस्य उत्तराभाद्रानक्षत्रेणाथस्य ध्रुवा सोनु नामधेयस्य उत्तराभाद्रानक्षत्रेणाथस्य सुरेश नामधेयस्य अश्विनी नक्षत्रे मेषराशिनाथस्य बसवकुमार नामधेयस्य पूर्वाषाढानक्षत्रेणाथस्य किरण नामधेयस्य रेवती नक्षत्रेणाथस्य उमेश भीमप्प रुद्रापुरनामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशिनाथस्य पालाक्षी नाम्न्याः चित्तानक्षत्रे तुलाराशिनाथः रविकुमार नामधेयस्य भरणी नक्षत्रे मेषराशिनाथस्य आशिक नामधेयस्य मृगशिरा नक्षत्रे मिथुनराशिनाथस्य संजीव नामधेयस्य रोहिणी नक्षत्रे वृषभराशिनाथस्य प्रदीप नामधेयस्य चित्ता नक्षत्रे तुलाराशिनाथस्य प्रदीप हेच नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य हरीश नामधेयस्य मृगशिरा नक्षत्रे जातस्य लक्ष्मण नामधेयस्य भरणी नक्षत्रे मेषराशिनाथस्य वेंकटेश नामधेयस्य पुनोसो नक्षत्रे मिथुनराशिनाथस्य नवीन कुमार नामधेयस्य अनुराधा नक्षत्रे श्रीराशिनाथस्य शिवकुमार नामधेयस्य विशाखा नक्षत्रे तुलाराशिनाथस्य लक्ष्मण ईरय्यनायक नामधेयस्य अश्विनी नक्षत्रे मेषराशिनाथस्य विनायक शेट्टी नामधेयस्य अश्विनी नक्षत्रे मेषराशिनाथस्य लावण्यानाम्याः भरणी नक्षत्रे मेषराशिनाथस्य राजेश नामधेयस्य स्वाति नक्षत्रे तुलाराशिनाथस्य बसवलिंगय्य नामधेयस्य रोहिणी नक्षत्रे वृषभराशिनाथस्य शिवकुमार नामधेयस्य श्रवणा नक्षत्रे मकरराशिनाथस्य धनंजय नामधेयस्य पूर्वाषाढा नक्षत्रे धनुराशिनाथस्य सिद्धलिंगस्वामी नामधेयस्य शतभिषा नक्षत्रे कुंभराशिनाथस्य चिदानंद नामधेयस्य अश्विनी नक्षत्रे मेषराशिनाथस्य नारा श्रावणी नाम्न्याः उत्तराभाद्रा नक्षत्रे मीनराशिनाथस्य धनंजय नामधेयस्य पूर्वाषाढा नक्षत्रे जातस्य मंजुनाथ नामधेयस्य मघा नक्षत्रे जातस्य श्रीनिवास नामधेयस्य रेवती नक्षत्रे मीनराशिनाथस्य प्रदीप कुमार नामधेयस्य स्वाति नक्षत्रे तुलाराशिनाथस्य मधु नाम्न्याः श्रवणा नक्षत्रे मकरराशिनाथ जातस्य पुनीत कुमार नामधेयस्य हस्ता नक्षत्रे जातस्य परमानंद नामधेयस्य पंडरीनाथ बांधेकर नामधेयस्य हस्ता नक्षत्रे जातस्य ऋषान नामधेयस्य चित्ता नक्षत्रे तुलाराशिनाथस्य दाक्षायिणी नाम्न्याः रोहिणी नक्षत्रे जातस्य श्रीशैल गुरुबसय्य मास्तर नामधेयस्य मघा नक्षत्रे जातस्य बसवराज नामधेयस्य मृगशिरा नक्षत्रे जातस्य लोकनाथ नामधेयस्य भरणी नक्षत्रे मेषराशिनाथस्य डी निंगप्प नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशिनाथस्य ममता वैकोट्यान् नामधेयस्य आश्लेषा नक्षत्रे कर्काटकराशिनाथस्य गगन भरद्वाज नामधेयस्य धनिष्ठा नक्षत्रे जातस्य तेजस नामधेयस्य विशाखा नक्षत्रे तुलाराशिनाथस्य नागराज वीणा नवमीनाम्याः आश्लेषा नक्षत्रे कर्काटकराशिनाथः संतोष लक्ष्मेश्वर नामधेयस्य श्रवणा नक्षत्रे जातस्य भाग्यराव नामधेयस्य मूला नक्षत्रे जातस्य मूला नक्षत्रे जातायाः सुदर्शन नामधेयस्य मघा नक्षत्रे सिंहराशिनाथस्य लिंगराज नामधेयस्य भरणी नक्षत्रे मेषराशिनाथः मल्लिकार्जुन नामधेयस्य अश्विनी नक्षत्रे मेषराशिनाथस्य सुमार राजशेखर नामधेयस्य शतभिषा नक्षत्रे कुंभराशिनाथस्य कांतराज नामधेयस्य मृगशिरा नक्षत्रे जातस्य श्रीहर्षा नामधेयस्य भरणी नक्षत्रे मेषराशिनाथस्य बालाजी नामधेयस्य रोहिणी नक्षत्रे वृषभराशिनाथस्य दीपक नामधेयस्य अश्विनी नक्षत्रे मेषराशिनाथस्य वेंकटरमण प्रसाद नामधेयस्य भरणी नक्षत्रे मेषराशिनाथस्य सजना नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशिनाथस्य महेश जी नामधेयस्य विशाखा नक्षत्रे तुलाराशिनाथस्य मोहन कुमार नामधेयस्य वृषा नक्षत्रे कर्काटकराशिनाथस्य अक्षिदानाम्याः अश्विनी नक्षत्रे मेषराशिनाथस्य प्रकाश मारुति कल्लूर नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य उमेश शनै नामधेयस्य मघा नक्षत्रे सिंहराशिनाथस्य बालकुमार नामधेयस्य रोहिणी नक्षत्रे वृषभराशिनाथस्य रमेश नामधेयस्य विशाखा नक्षत्रे जातस्य देवराज नामधेयस्य हस्ता नक्षत्रे कन्या राशिनाथस्य बालचंद्रशेखर नामधेयस्य पूर्वाषाढा नक्षत्रे जातस्य जगदीश नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य उमेश पूजारी नामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिकराशिनाथस्य प्रेम राममूर्ति नामधेयस्य आर्द्रा नक्षत्रे जातस्य उमेश गुरुलिंगप्प गौड्र देसाई नामधेयस्य कृत्तिका नक्षत्रे जातस्य नम्रता मंजुनाथ नामधेयस्य अनुराधा नक्षत्रे जातस्य नागेन्द्र आर नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशिनाथस्य हर्ष नामधेयस्य वृषा नक्षत्रे जातस्य आर्यन नामधेयस्य कृत्तिका नक्षत्रे जातस्य दीपू नामधेयस्य नाम्न्याः अश्विनी नक्षत्रे मेषराशिनाथायाः शशांत सी आर नामधेयस्य श्रवणा नक्षत्रे जातस्य मीनाक्षी हडपद नामधेयस्य पुनसो नक्षत्रे जातस्य गीता नाम्न्याः धनिष्ठा नक्षत्रे जातायाः मंजुनाथ नामधेयस्य मूला नक्षत्रे जातस्य देवराज नामधेयस्य रेवती नक्षत्रे जातस्य सुभाष नामधेयस्य मृगशिरा नक्षत्रे जातस्य सिद्धराज नामधेयस्य कृत्तिका नक्षत्रे जातस्य चंद्रशेखरय्य नामधेयस्य रेवती नक्षत्रे मीनराशिनाथस्य सिद्धेश नामधेयस्य अश्विनी नक्षत्रे जातस्य नंजुण्डस्वामी नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशिनाथस्य रूपा बी नामधेयस्य अश्विनी नक्षत्रे मेषराशिनाथस्य सतीश नामधेयस्य शतभिषा नक्षत्रे कुंभराशिनाथस्य अजय आर्यन काणद नामधेयस्य
उत्तराभाद्रानक्षत्रे मीनराशौ जातस्य रोहन् आर्यस्नामधेयस्य स्वातिनक्षत्रे तुलाराशौ जातस्य विजयलक्ष्मी शिवानन्द पूर्वीमठनामधेयस्य आश्लेषानक्षत्रे जातस्य बलराम नामधेयस्य मूलानक्षत्रे जातस्य अय्यण्ण नामधेयस्य पुब्बानक्षत्रे सिंहराशौ जातस्य लता शरत् नामधेयस्य अश्विनक्षत्रे मेषराशौ जातस्य देवम्मा नामधेयस्य नाम्न्याः मूलानक्षत्रे धनुराशौ जातायाः प्रियाङ्का नाम्न्याः पूर्वाभद्रानक्षत्रे कुम्भराशौ जातायाः अन्नपूर्णा नाम्न्याः कृत्तिकानक्षत्रे जातायाः यतुश्च नामधेयस्य नाम्न्याः मूलानक्षत्रे धनुराशौ जातायाः गुरुप्रसाद नामधेयस्य शतभिषानक्षत्रे कुम्भराशौ जातस्य विनोद ईरप्प वडिगेर नामधेयस्य पुष्यानक्षत्रे जातस्य सिद्धप्प नामधेयस्य पुनर्वसु नक्षत्रे जातस्य विजयकुमार नामधेयस्य स्थानक्षत्रे जातस्य शिवकुमार नामधेयस्य श्रवणानक्षत्रे जातस्य लोकेश एमजे नामधेयस्य भरणी नक्षत्रे जातस्य वीरेश नामधेयस्य उत्तराषाढानक्षत्रे जातस्य निल्सन गेब्रिएल फर्नांडिस नामधेयस्य पुनसु नक्षत्रे जातस्य नागेश नामधेयस्य लुनाधानक्षत्रे श्रीगणाशो जातस्य सुरेश नामधेयस्य शतभीषानक्षत्रे कुम्भराशो जातस्य वेणुगोपालगौड नामधेयस्य श्रवणानक्षत्रे मकरराशो जातस्य मान्यश्रीनाम्न्याः मघानक्षत्रे सिंहराशो जातस्य संगमेश नामधेयस्य रेवती नक्षत्रे मीनराशौ जातस्य राजेन्द्र नामधेयस्य आर्द्रा नक्षत्रे मिथुनराशौ जातस्य तिरुमलेश नामधेयस्य आश्लेषानक्षत्रे कर्काटकराशौ जातस्य मंजुनाथ नामधेयस्य मघानक्षत्रे सिंहराशौ जातस्य एमजी पुट्टाचार्य नामधेयस्य हस्तानक्षत्रे कन्याराशौ जातस्य संतोष किंजोड़ी नामधेयस्य रोहिणी नक्षत्रे वृषभराशौ जातस्य सतीश कुमार नामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशौ जातस्य लताश्री सुप्रीत नामधेयस्य अश्विनी नक्षत्रे मेषराशौ जातस्य सुरेश काशीमठ नामधेयस्य विशाखानक्षत्रे जातस्य मनोज बी ए नामधेयस्य मघानक्षत्रे सिंहराशौ जातस्य चंद्रशेखर नामधेयस्य उत्तराभाद्रानक्षत्रे मीनराशौ जातस्य रेवणसिद्धप्प नामधेयस्य हस्तानक्षत्रे जातस्य पवित्रा नाम्न्याः श्रीनक्षत्रे जातायाः मंजुनाथ नामधेयस्य मृगशिरानक्षत्रे जातस्य गिरिजम्मा बीहच नामधेयस्य पुष्यानक्षत्रे जातस्य रंजित नामधेयस्य कृत्तिकानक्षत्रे जातस्य रघु नामधेयस्य चित्तानक्षत्रे जातस्य चेतन मंजू नामधेयस्य आर्द्रानक्षत्रे मिथुनराशौ जातस्य संगीतानाम्न्याः अश्विनक्षत्रे मेषराशौ जातस्य मंजुनाथ नामधेयस्य मघानक्षत्रे सिंहराशौ जातस्य केशव आचार्य नामधेयस्य रोहिणी नक्षत्रे जातस्य युवराज नामधेयस्य कृत्तिकानक्षत्रे जातस्य बालाजी नामधेयस्य मृगशिरानक्षत्रे मिथुनराशौ जातस्य वेदावती नाम्न्याः मृगशिरानक्षत्रे मिथुनराशौ जातस्य अम्मुश्री नामधेयस्य कृत्तिकानक्षत्रे जातस्य वीरेश नामधेयस्य पूर्वाभाद्रानक्षत्रे कुम्भराशौ जातस्य अभिषेक नामधेयस्य श्रवणानक्षत्रे जातस्य श्रीनिवास नामधेयस्य चित्तानक्षत्रे तुलाराशौ जातस्य षडक्षरी नामधेयस्य हस्तानक्षत्रे कन्याराशौ जातस्य संतोष भूषडी नामधेयस्य मृगशिरानक्षत्रे मिथुनराशौ जातस्य जीवनसी नामधेयस्य उत्तराषाढानक्षत्रे जातस्य परमेश्वर एसपी नामधेयस्य हस्तानक्षत्रे कन्याराशौ जातस्य रामलिंगय्य नामधेयस्य चित्तानक्षत्रे जातस्य वेंकटेशमूर्ति नामधेयस्य रोहिणी नक्षत्रे जातस्य आंजनेय नामधेयस्य कृत्तिकानक्षत्रे जातस्य रश्मि वी आर नामधेयस्य पुष्यानक्षत्रे कर्काटकराशौ जातस्य पुनीत कुमार नामधेयस्य रोहिणी नक्षत्रे जातस्य ममता वी ग्राम नामधेयस्य पुष्यानक्षत्रे जातस्य चिराग नागराज खारवी नाम्न्याः रेवती नक्षत्रे मीनराशौ जातस्य विनोदराज नामधेयस्य निष्ठानक्षत्रे जातस्य वेंकटेश नामधेयस्य मृगशिरानक्षत्रे जातस्य सैयद इब्राहिम नामधेयस्य विशाखानक्षत्रे तुलाराशौ जातस्य रमेश मारुति हनुमप्पनवर्नामधेयस्य हनुमन्नवर्नामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशौ जातस्य यतिराज नामधेयस्य मूलानक्षत्रे धनुराशौ जातस्य किरणकुमार नामधेयस्य मृगशिरानक्षत्रे जातस्य निवेदिता मृत्युंजय कुरट्टि नामधेयस्य भरणी नक्षत्रे मेषराशौ जातस्य लोकेश नामधेयस्य भरणी नक्षत्रे मेषराशौ जातस्य ललिता चिक्कमठ कुमारस्वननगर नामधेयस्य अश्विनी नक्षत्रे जातस्य चिदानंद नामधेयस्य आर्द्रा नक्षत्रे जातस्य यतीश कुमार नामधेयस्य रेवती नक्षत्रे मीनराशौ जातस्य हरेन्द्र शौर्य नामधेयस्य पुनसो नक्षत्रे जातस्य मुट्टेप्प नामधेयस्य मघानक्षत्रे जातस्य मौनश्री नाम्न्याः विशाखानक्षत्रे जातायाः गिरीश कुमार नामधेयस्य दृष्टानक्षत्रे जातस्य रघुनाथ नामधेयस्य ज्येष्ठानक्षत्रे श्रीगणाशौ जातस्य कलावती नाम्न्याः चित्तानक्षत्रे तुलाराशौ जातायाः महादेव स्वामी नामधेयस्य वृणी नक्षत्रे मेषराशौ जातस्य उदय कुमार नामधेयस्य कृत्तिकानक्षत्रे जातस्य शैलेश नामधेयस्य श्रवणा नक्षत्रे मकरराशौ जातस्य एमजी प्रकाश नामधेयस्य चित्तानक्षत्रे तुलाराशौ जातस्य विद्या प्रकाश नामधेयस्य शतभिषा नक्षत्रे कुम्भराशौ जातस्य दूरदुंडी नामधेयस्य कृत्तिकानक्षत्रे जातस्य चैत्रानाम्न्याः वृणी नक्षत्रे मेषराशौ जातायाः आनंद शिवगुंड अजूर नामधेयस्य हस्तानक्षत्रे जातस्य
श्वेता श्रीनाथप्रभुनामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशिनाथस्य गिरिधरनामधेयस्य अनिष्टानक्षत्रे जातस्य श्रीरक्षालिङ्गराज इङ्गळल्लिनामधेयस्य शतभिषानक्षत्रे कुम्भराशिजातस्य नागलक्ष्मीनाम्न्याः विशाखानक्षत्रे जातायाः सोमशेखरनामधेयस्य अश्विनक्षत्रे जातस्य अनुषानाम्न्याः पूर्वा पुब्बानक्षत्रे सिंहराशिजातायाः ओजस्वीनाम्न्याः रोहिणीनक्षत्रे वृषभराशिजातस्य वीरनगौड चिदानन्द वीरनगौडनामधेयस्य रोहिणीनक्षत्रे वृषभराशिजातस्य मुदिनाथनामधेयस्य मघानक्षत्रे जातस्य खरिगूळीनाम्न्याः मृगशिरानक्षत्रे जातायाः आदित्यषष्टिनामधेयस्य कृत्तिकानक्षत्रे जातस्य ईशान्वी तक्षवीनामधेयस्याम्न्याः कृत्तिकानक्षत्रे जातायाः पुनीतकुमार नागराजनामधेयस्य हस्तानक्षत्रे जातस्य मञ्जुनाथनामधेयस्य मघानक्षत्रे सिंहराशौ जातस्य पवनकुमारनामधेयस्य उत्तराफल्गुनीनक्षत्रे जातस्य शिवराज मत्तिघट्टिनामधेयस्य उत्तराषाढानक्षत्रे जातस्य तनुष्नामधेयस्य विशाखानक्षत्रे जातस्य देवय्य रेवय्य बसवन्नी हालदेवरमठनामधेयस्य पूर्वाफल्गुनीनक्षत्रे जातस्य रञ्जित् चिप्लूणकर्नामधेयस्य पूर्वाषाढानक्षत्रे जातस्य पद्मनाभकम्पलीनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशौ जातस्य रमेश वि अर्काचार्यनामधेयस्य स्वातिनक्षत्रे जातस्य धृत्वान्नामधेयस्य रेवतीनक्षत्रे वीरराशौ जातस्य सिद्धप्पमट्टूर्नामधेयस्य अनुराधानक्षत्रे वृश्चिकराशौ जातस्य हुच्चप्पनामधेयस्य रोहिणीनक्षत्रे वृषभराशौ जातस्य शशिधरनामधेयस्य उत्तराभाद्रानक्षत्रे मीनराशौ जातस्य प्रशान्तनामधेयस्य हस्तानक्षत्रे कन्याराशौ जातस्य अशोककुमारनामधेयस्य वृणीनक्षत्रे मेषराशौ जातस्य अरुणकुमारनामधेयस्य अश्विनक्षत्रे मेषराशौ जातस्य लक्ष्मणनामधेयस्य अश्विनक्षत्रे मेषराशौ जातस्य सुमलतानाम्न्याः कृत्तिकानक्षत्रे जातस्य मेघनाथनामधेयस्य मघानक्षत्रे जातस्य हेमन्तकुमारनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशौ जातस्य लक्ष्मीकान्तनामधेयस्य शतभिषानक्षत्रे कुम्भराशौ जातस्य चन्द्रेकरनामधेयस्य रेवतीनक्षत्रे मीनराशौ जातस्य मधुनामधेयस्य मघानक्षत्रे सिंहराशौ जातस्य सीतारामनामधेयस्य शतभिषानक्षत्रे कुम्भराशौ जातस्य दोड्डपीरय्यनामधेयस्य मूलानक्षत्रे धनुराशौ जातस्य रङ्गास्वामिनामधेयस्य चित्तानक्षत्रे जातस्य चेतनकुमारनामधेयस्य अश्विनक्षत्रे जातस्य राकेशनामधेयस्य रोहिणीनक्षत्रे वृषभराशौ जातस्य रामजी सोनीनाम्न्याः पुनःसोनक्षत्रे मिथुनराशौ जातायाः भाग्यानाम्न्याः मूलानक्षत्रे धनुराशौ जातायाः नागराजनामधेयस्य उत्तराभाद्रानक्षत्रे वीरराशौ जातस्य नारायणस्वामिनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशौ जातस्य शशान्तनामधेयस्य श्रवणानक्षत्रे जातस्य वेणुगोपालनामधेयस्य रेवतीनक्षत्रे जातस्य मालाश्रीनाम्न्याः मघानक्षत्रे सिंहराशौ जातायाः हिरेहाळ् करडि दोड्डप्रसादनामधेयस्य अश्विनक्षत्रे जातस्य पद्मनाभनामधेयस्य उत्तराषाढानक्षत्रे जातस्य लोकेशनामधेयस्य भरणीनक्षत्रे मेषराशौ जातस्य हेमलतानाम्न्याः भरणीनक्षत्रे जातायाः बसवराजनामधेयस्य वृषभनक्षत्रे जातस्य राजेश विश्वकर्मनामधेयस्य चित्तानक्षत्रे तुलाराशौ जातस्य ओङ्कारप्पनामधेयस्य आर्द्रानक्षत्रे मिथुनराशौ जातस्य हनुमन्तराजनामधेयस्य मृगशिरानक्षत्रे जातस्य वनितानाम्न्याः रोहिणीनक्षत्रे जातस्य राहुलनामधेयस्य पूर्वाफल्गुनीनक्षत्रे जातस्य ननादन्नामधेयस्य अनुराधानक्षत्रे वृश्चिकराशौ जातस्य मौनेश बडिगेरनामधेयस्य ज्येष्ठानक्षत्रे जातस्य शङ्कराचार्यनामधेयस्य श्रवणानक्षत्रे मकरराशौ जातस्य नागराजनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशौ जातस्य मञ्जुनाथ अङ्गडिनामधेयस्य रोहिणीनक्षत्रे वृषभराशौ जातस्य महेश मठपतिनामधेयस्य मघानक्षत्रे सिंहराशौ जातस्य श्रीशैलमल्लिकार्जुननामधेयस्य हिरेमठनामधेयस्य मूलानक्षत्रे धनुराशौ जातस्य सरोजानाम्न्याः धनिष्ठानक्षत्रे जातस्य सविता दीक्षित् नामधेयस्य पूर्वाषाढानक्षत्रे जातस्य जेनुकल्गौडनामधेयस्य अश्विनीनक्षत्रे जातस्य हरिप्रसादनामधेयस्य स्वातिनक्षत्रे तुलाराशौ जातस्य सतीश हिरेमणिनामधेयस्य अश्विनीनक्षत्रे जातस्य सिद्धलिङ्गेश्वरनामधेयस्य चित्तानक्षत्रे जातस्य जगदीशनामधेयस्य उत्तराभाद्रानक्षत्रे वीरराशौ जातस्य निखिल वीरेश नामधेयस्य अनुराधानक्षत्रे वृश्चिकराशौ जातस्य दोड्डरेवण्णनामधेयस्य रेवतीनक्षत्रे वीरराशौ जातस्य राघवेन्द्र नामधेयस्य भरणीनक्षत्रे मेषराशौ जातस्य अभिषेकनामधेयस्य कृत्तिकानक्षत्रे जातस्य शशिकुमारनामधेयस्य श्रवणानक्षत्रे मकरराशौ जातस्य बसवराज सुलगरप्पनामधेयस्य मूलानक्षत्रे धनुराशौ जातस्य रविकुमारनामधेयस्य चित्तानक्षत्रे जातस्य रविशङ्करनामधेयस्य स्वातिनक्षत्रे जातस्य दिनेशनामधेयस्य पूर्वाभाद्रानक्षत्रे कुम्भराशौ जातस्य सतीशनामधेयस्य हस्तानक्षत्रे कन्याराशौ जातस्य आशानाम्न्याः अश्विनीनक्षत्रे मेषराशौ जातायाः लक्ष्मीकान्तनामधेयस्य
लक्ष्मीकान्तरेड्डी नामधेयस्य अश्विनी नक्षत्रे व्यसनाशोजातस्य नागराज नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशोजातस्य सुन्दरेश नामधेयस्य शतभिषा नक्षत्रे कुम्भराशोजातस्य सत्यनारायण हेगडे नामधेयस्य षोडा नक्षत्रे मकरराशोजातस्य यतीश BR नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशोजातस्य मंजुनाथ नामधेयस्य मघा नक्षत्रे सिंहराशोजातस्य नन्दिनीनां याः स्थानकृते कन्याराशोजातस्य हरीश नामधेयस्य पुनर्वसो नक्षत्रे मिथुनराशोजातस्य वेङ्कटेश नामधेयस्य अश्विनी नक्षत्रे मेषराशोजातस्य गुरुराज हुक्केरि नाम्न्याः नामधेयस्य उत्तराभाद्रा नक्षत्रे मीनराशोजातस्य प्रशान्त मसयप्पनवर नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य लक्ष्मीकान्त मल्लिकार्जुन कोहली नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य रामचन्द्रराव सिन्धे नामधेयस्य चित्ता नक्षत्रे जातस्य महान्तेशप्प नामधेयस्य पूरा फल्गुनी नक्षत्रे जातस्य प्रवीण R नामधेयस्य अश्विनी नक्षत्रे जातस्य अंबिका रुद्रेश नामधेयस्य मृगशिरा नक्षत्रे जातस्य आनंद नामधेयस्य आर्द्रा नक्षत्रे मिथुनराशोजातस्य सौम्या नाम्न्याः स्वाति नक्षत्रे तुलाराशोजातस्य भार्गव प्रसन्न नामधेयस्य पूर्वाषाढा नक्षत्रे जातस्य सतीश नामधेयस्य रोहिणी नक्षत्रे वृषभराशोजातस्य कविता नाम्न्याः मृगशिरा नक्षत्रे मिथुनराशोजातस्य महेश नामधेयस्य धनिष्ठा नक्षत्रे मकरराशोजातस्य उमा महेश्वर नामधेयस्य कृत्तिका नक्षत्रे जातस्य आद्या नाम्न्याः भरणी नक्षत्रे मेषराशोजातस्य वीरभद्रस्वामी नामधेयस्य रोहिणी नक्षत्रे वृषभराशोजातस्य गट्स अर्जुन रेड्डी नामधेयस्य कृत्तिका नक्षत्रे जातस्य संदीप कुमार नामधेयस्य अनुराधा नक्षत्रे श्रीराशोजातस्य रुचिता नाम्न्याः स्वाति नक्षत्रे तुलाराशोजातस्य विभा सारिका गौड नामधेयस्य नाम्न्याः हस्ता नक्षत्रे कन्या राशोजातायाः टीके सुब्रह्मण्य शर्मणः पूर्वा फल्गुनी नक्षत्रे जातस्य अरुणा रवि नामधेयस्य कृत्तिका नक्षत्रे जातस्य मंजुनाथ नामधेयस्य मृगशिरा नक्षत्रे मिथुनराशोजातस्य रवि पूजारी नाम्न्याः रवि पूजारी नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य मंजुनाथ नामधेयस्य निष्ठा नक्षत्रे जातस्य रजिता नाम्न्याः भरणी नक्षत्रे मेषराशोजातस्य पुरोहित गुरुपाद होरकेरी नामधेयस्य अश्लेषा नक्षत्रे जातस्य शिवप्रसाद नामधेयस्य भरणी नक्षत्रे मेषराशोजातस्य मंजुला नाम्न्याः रोहिणी नक्षत्रे वृषभराशोजातस्य कावेरी अरुणपाटील नामधेयस्य श्रवणा नक्षत्रे जातस्य कीर्तन नामधेयस्य मृगशिरा नक्षत्रे मिथुनराशोजातस्य श्रुहि नाम्न्याः मघा नक्षत्रे सिंहराशोजातायाः रम्या नाम्न्याः चित्ता नक्षत्रे जातायाः मंजुनाथ नामधेयस्य शतभिषा नक्षत्रे जातस्य नवीन कुमार नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशोजातायाः विनोद वर्णेकर नामधेयस्य मृगशिरा नक्षत्रे जातस्य बच्चेगौड नामधेयस्य मूला नक्षत्रे जातस्य सत्यनारायण शर्मणः शतभिषा नक्षत्रे कुम्भराशोजातायाः जातस्य शिवण्णके नामधेयस्य मृगशिरा नक्षत्रे जातस्य गोविंद नामधेयस्य उत्तरा फल्गुनी नक्षत्रे कन्याराशोजातायाः मास्तिगौड नामधेयस्य मघा नक्षत्रे सिंहराशोजातस्य नागराज नामधेयस्य पुनसो नक्षत्रे मिथुनराशोजातस्य मंजुनाथ नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य कुमार नामधेयस्य पूर्वा फल्गुनी नक्षत्रे जातस्य महेशबाबु नामधेयस्य मृगशिरा नक्षत्रे जातस्य लिंगराज नामधेयस्य भरणी नक्षत्रे जातस्य परीक्षित नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य नागसुंदर नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य ममता नाम्न्याः मघा नक्षत्रे सिंहराशोजातस्य शिवशंकर नामधेयस्य स्वाति नक्षत्रे तुलाराशोजातस्य गंगाधर नामधेयस्य विशाखा नक्षत्रे जातस्य रवि नामधेयस्य चित्ता नक्षत्रे तुलाराशोजातस्य शिवानंद नामधेयस्य पुष्या नक्षत्रे कर्काटक राशोजातस्य संतोष कुमार नामधेयस्य पुष्या नक्षत्रे कर्काटक राशोजातस्य बसवनाथ मल्लप्प दण्डिना नामधेयस्य रोहिणी नक्षत्रे जातस्य ईरय्य नामधेयस्य मघा नक्षत्रे जातस्य संगमेश असुंडी नामधेयस्य रोहिणी नक्षत्रे जातस्य चैत्रा नाम्न्याः एते नक्षत्रे जातायाः पवित्रा नाम्न्याः उत्तराभाद्रा नक्षत्रे जातायाः दासप्प सुरुलिहल्लि नामधेयस्य रेवती नक्षत्रे जातस्य मल्लिकार्जुन नामधेयस्य पूर्वा फल्गुनी नक्षत्रे जातस्य चंद्रशेखर नामधेयस्य अश्विनी नक्षत्रे जातस्य वीरेश नामधेयस्य पुनसो नक्षत्रे जातस्य रक्षित नामधेयस्य चित्ता नक्षत्रे तुलाराशोजातस्य सुरेश कुमार नामधेयस्य अश्विनी नक्षत्रे मेषराशोजातस्य शिवकुमार नामधेयस्य पुष्या नक्षत्रे कर्काटक राशोजातस्य योगेश नामधेयस्य मूला नक्षत्रे धनुराशोजातस्य तिलक राज नामधेयस्य मघा नक्षत्रे सिंहराशोजातस्य लोकेश नामधेयस्य भरणी नक्षत्रे मेषराशोजातस्य स्वाति नक्षत्रे स्वाति नाम्न्याः पुनसो नक्षत्रे जातायाः चरित नामधेयस्य अश्विनी नक्षत्रे जातस्य सारिका प्रभु नाम्न्याः पुनसो नक्षत्रे जातायाः शान्तमल्लेश नामधेयस्य अनुराधा नक्षत्रे श्रीराशोजातस्य यक्षिदा नाम्न्याः मूला नक्षत्रे जातायाः हेमन्त नामधेयस्य अश्लेषा नक्षत्रे जातस्य अरुण बापू गौडन पाटील नामधेयस्य भरणी नक्षत्रे जातस्य कुमारस्वामी नामधेयस्य आर्द्रा नक्षत्रे मिथुनराशोजातस्य सुष्मा नाम्न्याः पूर्वाषाढा नक्षत्रे धनुराशोजातस्य सतीश सुरेश कंबार नामधेयस्य चित्ता नक्षत्रे जातस्य धनलक्ष्मी नाम्न्याः उत्तराभाद्रा नक्षत्रे मीनराशोजातस्य
मधु देसाई नाम्न्याः उत्तराफल्गुनी नक्षत्रेण तस्य विश्रुत नामधेयस्य रोहिणी नक्षत्रेण तस्य आनंद नामधेयस्य कृत्तिका नक्षत्रेण तस्य शशिधर नामधेयस्य शतभिषा नक्षत्रे कुम्भराशो तस्य शिवण्ण नामधेयस्य पूर्वाफल्गुनी नक्षत्रेण तस्य वनस्वी गौड नामधेयस्य मघा नक्षत्रे सिंहराशो तस्य विजयकुमार नामधेयस्य ज्येष्ठा नक्षत्रे श्रीगराशो तस्य कांतराज नामधेयस्य मृगशिरा नक्षत्रे तस्य मनो टीएस नामधेयस्य स्वाति नक्षत्रे तुलाराशो तस्य अरुणासी नामधेयस्य रेवती नक्षत्रे तस्य महेश मणि नामधेयस्य कृत्तिका नक्षत्रे तस्य जयशंकर नामधेयस्य चित्ता नक्षत्रे तुलाराशो तस्य आलप्प नामधेयस्य रोहिणी नक्षत्रे तस्य शोभिता नाम्न्याः स्वाति नक्षत्रे तस्य यातायाः शिवानंद विठल शेट्टी नामधेयस्य पुष्या नक्षत्रे तस्य सान्वी पोतेदार नामधेयस्य चित्ता नक्षत्रे तस्य शशिकला नाम्न्याः श्रवणा नक्षत्रे तस्य प्रियदर्शिनी नाम्न्याः कृत्तिका नक्षत्रे तस्य राकेश नामधेयस्य पूर्वाषाढा नक्षत्रे तस्य प्रिया गुरु नामधेयस्य मूला नक्षत्रे तस्य विश्वनाथ नामधेयस्य कृत्तिका नक्षत्रे तस्य हेमंत गौड नामधेयस्य पुष्या नक्षत्रे कर्काटकराशो तस्य हेमंत गौड नामधेयस्य पुष्या नक्षत्रे कर्काटकराशो तस्य विनय कुमार नामधेयस्य पूर्वाभद्रा नक्षत्रे कुंभराशो तस्य देवराज नामधेयस्य रेवती नक्षत्रे वीरराशो तस्य नागवेणी संतोष बेण्णि नामधेयस्य रेवती नक्षत्रे वीरराशो तस्य गोविंदराज नामधेयस्य अर्धरा नक्षत्रे तस्य वर्षिता नाम्न्याः रोहिणी नक्षत्रे विठवनाशो जातायाः विशालाक्षी नाम्न्याः रोहिणी नक्षत्रे जातायाः नागेश नामधेयस्य अनुराधा नक्षत्रे श्रीगराशो जातस्य हेमावती नाम्न्याः पुष्या नक्षत्रे जातायाः प्रकाश नामधेयस्य मूला नक्षत्रे जातस्य मंजुनाथ रुळ्ळि नामधेयस्य पुष्या नक्षत्रे कर्काटकराशो जातस्य सुब्रह्मण्य नामधेयस्य शतभिषा नक्षत्रे कुम्भराशो जातस्य शिवकुमार नामधेयस्य पूर्वाभद्रा नक्षत्रे जातस्य हरीशराज नामधेयस्य अश्विनी नक्षत्रे जातस्य यजित शंकर नामधेयस्य ज्येष्ठा नक्षत्रे श्रीगराशो जातस्य शंकर नामधेयस्य पुष्या नक्षत्रे कर्काटकराशो जातस्य रविकुमार शंकर नारायण नामधेयस्य रेवती नक्षत्रे वीरराशो जातस्य मासिद्ध हंदिकुंद नामधेयस्य भरणी नक्षत्रे जातस्य शिवराज नामधेयस्य श्रवणा नक्षत्रे जातस्य कविता विनोद नामधेयस्य वृषरा नक्षत्रे जातस्य गुरुराज कुमार नामधेयस्य मृगशिरा नक्षत्रे शतभिषा नक्षत्रे कुंभराशो जातस्य गिरिजा नाम्न्याः स्वाति नक्षत्रे जातस्य कीर्तन कुमार नामधेयस्य अर्धरा नक्षत्रे जातस्य सुरेशय्य नामधेयस्य पूर्वाभाद्रा नक्षत्रे कुंभराशो जातस्य महेश नामधेयस्य मघा नक्षत्रे सिंहराशो जातस्य गुरुशान्तय्य नामधेयस्य रोहिणी नक्षत्रे जातस्य शिल्पा नाम्न्याः आर्द्रा नक्षत्रे मिथुनराशो जातायाः यशवन्त नामधेयस्य मूला नक्षत्रे धृतराशो जातस्य संतोष कुमार नामधेयस्य मूला नक्षत्रे जातस्य तिम्मेगौड नामधेयस्य विशाखा नक्षत्रे जातस्य सतीश मासणगी नामधेयस्य अनुराधा नक्षत्रे श्रीगराशो जातस्य नागराज नामधेयस्य रोहिणी नक्षत्रे जातस्य पल्लवी नाम्न्याः हस्ता नक्षत्रे जातस्य नागराज नामधेयस्य वृषरा नक्षत्रे जातस्य हरिणी नाम्न्याः पुष्या नक्षत्रे जातस्य मंजुनाथ नामधेयस्य मघा नक्षत्रे जातस्य गिरिजा दानशिरूर नामधेयस्य चित्ता नक्षत्रे जातस्य सुरेश नामधेयस्य शतभिषा नक्षत्रे जातस्य वीरेश कुमारस्वामी नामधेयस्य पुष्या नक्षत्रे जातस्य नित्यं राज श्रीनिवास देशभण्डारी नामधेयस्य हस्ता नक्षत्रे जातस्य श्रीशैल कल्याण शेट्टी नामधेयस्य मघा नक्षत्रे जातस्य अंकिता नागेश नामधेयस्य वृणी नक्षत्रे मेषराशो जातस्य प्रशांत हेगडे नामधेयस्य हस्ता नक्षत्रे जातस्य धनलक्ष्मी नाम्न्याः पूर्वाफल्गुनी नक्षत्रे जातस्य आञ्जनेय नामधेयस्य अश्विनी नक्षत्रे मेषराशो जातस्य किरण कुमार नामधेयस्य अश्विनी नक्षत्रे मेषराशो जातस्य शंकरय्य नामधेयस्य रोहिणी नक्षत्रे जातस्य संतोष कुमार नामधेयस्य मूला नक्षत्रे जातस्य भास्कर नामधेयस्य पूर्वाषाढा नक्षत्रे धनुराशो जातस्य विजय कुमार नामधेयस्य रेवती नक्षत्रे मीनराशो जातस्य मनोज प्रभाकर नामधेयस्य मघा नक्षत्रे सिंहराशो जातस्य सुरेश नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य हेमनगौड नामधेयस्य पुष्या नक्षत्रे जातस्य यमनूरप्प मुळ्ळूरु नामधेयस्य हस्ता नक्षत्रे जातस्य मुरली नामधेयस्य वृषरा नक्षत्रे जातस्य अश्वत्थनारायण नामधेयस्य कृत्तिका नक्षत्रे जातस्य वेंकटेश नायक नामधेयस्य विशाखा नक्षत्रे जातस्य गुरुराज उप्पार नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य महेश नामधेयस्य शेषा नक्षत्रे कर्काटकराशो जातस्य चंद्रशेखर नामधेयस्य रेवती नक्षत्रे वीरराशो जातस्य नागेन्द्र नामधेयस्य ज्येष्ठा नक्षत्रे श्रीगराशो जातस्य देवराज नामधेयस्य रेवती नक्षत्रे वीरराशो जातस्य श्रीनिवास मूर्ति नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य अज्जय्य स्वामी आराध्य मठ नामधेयस्य विशाखा नक्षत्रे जातस्य श्रीनिवास नामधेयस्य पूर्वाभद्रा नक्षत्रे जातस्य विनोद मेस्त शिरूर नामधेयस्य रोहिणी नक्षत्रे जातस्य धनराज नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य प्रकाश नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य गुरुराज नामधेयस्य अश्विनी नक्षत्रे जातस्य शारदा नाम्न्याः अश्लेषा नक्षत्रे जातायाः
कविता मंजुनाथनामधेयस्य पुनसोनक्षत्रे मिथुनराशोजातस्य वीरेश भद्रशेट्टिनामधेयस्य चित्तानक्षत्रेजातस्य संजय कुमारनामधेयस्य पूर्वाफल्गुनी नक्षत्रेणातस्य गीतानाम्याः धनिष्ठानक्षत्रे कुम्भराशोजातस्य प्रकाश मल्लिकार्जुनदेसाई नामधेयस्य स्थानक्षत्रे कन्यानाशोजातस्य कृष्णकुमारनामधेयस्य श्रवणानक्षत्रे मकरनाशोजातस्य सुनील के नामधेयस्य शतभिषानक्षत्रे कुम्भराशोजातस्य योगिदानाम्याः मूलानक्षत्रे ध्रुवनाशोजातस्य कुशालगौडनामधेयस्य आर्द्रानक्षत्रेणातस्य देवराजनामधेयस्य स्वेनक्षत्रे वेशनाशोजातस्य देवराजु नामधेयस्य उत्तराभाद्रानक्षत्रेजातस्य नन्दकुमारनामधेयस्य अनुराधानक्षत्रे श्रीग्राशोजातस्य रघु नामधेयस्य चित्तानक्षत्रेजातस्य अनिकेत नामधेयस्य पूर्वाषाढानक्षत्रेजातस्य प्रभाकरनामधेयस्य अश्विनक्षत्रेजातस्य शङ्करप्प वेङ्कप्प धारवाडनामधेयस्य अश्विनक्षत्रेजातस्य मंजुनाथनामधेयस्य कृत्तिकानक्षत्रेजातस्य मल्लिकार्जुन हेमाम्बनामधेयस्य पुष्यानक्षत्रेजातस्य नन्दकुमारनामधेयस्य पूर्वाफल्गुनी नक्षत्रेजातस्य राजेश नामधेयस्य स्वातिनक्षत्रे तुलाराशोजातस्य चन्द्रकान्त कंबारनामधेयस्य मृगशिरानक्षत्रेजातस्य जगदीशनामधेयस्य उत्तराषाढानक्षत्रेजातस्य महेन्द्रनामधेयस्य मघानक्षत्रे सुब्राशोजातस्य रमेश के नामधेयस्य रोहिणीनक्षत्रे वृषभनाशोजातस्य मारुति रामानुजदासन्नामधेयस्य श्रीनक्षत्रेजातस्य गुरुमूर्तिनामधेयस्य रोहिणीनक्षत्रेजातस्य ललिता भरतक्कनामधेयस्य भरणीनक्षत्रेजातस्य ज्योतिनाम्याः मूलानक्षत्रेजातायाः चित्रशेखरनामधेयस्य रेवतीनक्षत्रेजातस्य कार्तिकनामधेयस्य अश्विनक्षत्रे मेषराशोजातस्य कल्याणी बाबूराव नामधेयस्य ज्येष्ठानक्षत्रे श्रीगणाशोजातस्य लता नाम्याः मूलानक्षत्रे धनुराशोजातायाः गुरुराजनामधेयस्य पूर्वाभाद्रानक्षत्रे कुम्भराशोजातस्य महादेवनामधेयस्य अश्विनक्षत्रे मेषराशोजातस्य पी श्रीनिवासनामधेयस्य अश्विनक्षत्रे मेषराशोजातस्य आकाशनामधेयस्य कृत्तिकानक्षत्रेजातस्य लतेशराव दलवेनामधेयस्य अश्विनक्षत्रे मेषराशोजातस्य भाग्यानाम्याः पूर्वाषाढानक्षत्रे धनुराशोजातायाः पद्मश्रीनाम्याः उत्तराषाढानक्षत्रेजातायाः करवीरम्मानाम्याः वृषरानक्षत्रेजातायाः मृत्युञ्जयनामधेयस्य मूलानक्षत्रे धनुराशोजातायाः गुरुप्रभादनामधेयस्य पूर्वाभाद्रानक्षत्रेजातस्य भुवनेश्वरीनाम्याः निष्ठानक्षत्रेजातायाः ओंकार सज्जन्नामधेयस्य रोहिणीनक्षत्रेजातस्य मंजप्प चन्नवसप्प जेनियकोप्पनामधेयस्य पूर्वाफल्गुनी नक्षत्रेजातस्य वेदावतीनाम्याः रोहिणीनक्षत्रेजातायाः वेदश्रीनाम्याः मृगशिरानक्षत्रेजातायाः हनीशगौडनामधेयस्य पुष्यानक्षत्रेजातायाः नयनानाम्याः अनुराधानक्षत्रे वृश्चिकराशोजातायाः सुरेश तिम्मण्ण होनकुप्पिनामधेयस्य वृषणानक्षत्रेजातस्य अक्षय दीपक महालेनामधेयस्य आर्द्रानक्षत्रे मिथुनाशोजातस्य रमेश नामधेयस्य चित्तानक्षत्रे तुलाराशोजातस्य हरीश कुमार नामधेयस्य आश्लेषानक्षत्रे कर्काटकराशोजातस्य रङ्गनाथनामधेयस्य पूराषाढानक्षत्रे धनुराशोजातस्य शिवशङ्करनामधेयस्य स्वातिनक्षत्रे तुलाराशोजातस्य महान्तेश अशोक नामधेयस्य अशोक अंबी नामधेयस्य अनुराधानक्षत्रे श्रीगणाशोजातस्य उमेश नामधेयस्य कृत्तिकानक्षत्रेजातस्य कीर्तनानाम्याः पुनसोनक्षत्रे मिथुनराशोजातायाः रविशङ्करनामधेयस्य मूलानक्षत्रे धनुराशोजातस्य चेतन्नामधेयस्य अश्विनक्षत्रे मेषराशोजातस्य जगदीशनामधेयस्य पूर्वाषाढानक्षत्रे धनुराशोजातस्य चेतनकुमारनामधेयस्य विशाखानक्षत्रे तुलाराशोजातस्य भाग्यम्मा वीरभद्रय्यनामधेयस्य पूर्वाषाढानक्षत्रे धनुराशोजातस्य जयनामधेयस्य कृत्तिकानक्षत्रे वृषभनाशोजातस्य प्रसादकुमारनामधेयस्य अश्विनक्षत्रे मेषराशोजातस्य चन्द्रशेखरनामधेयस्य रेवतीनक्षत्रे वीरराशोजातस्य वर्धमान अनन्त उपाध्यनामधेयस्य श्रवणानक्षत्रे मकरनाशोजातस्य रामकृष्ण जन्नूनामधेयस्य मूलानक्षत्रेजातस्य योगानन्दनामधेयस्य मूलानक्षत्रेजातस्य सुरेश नामपुरुषोत्तमनामधेयस्य स्थानक्षत्रेजातस्य आनन्दवगीरनामधेयस्य रोहिणीनक्षत्रेजातस्य अद्विक्नामधेयस्य कृत्तिकानक्षत्रेजातस्य महालक्ष्मीनाम्याः मघानक्षत्रेजातस्य श्रीनिवासनामधेयस्य स्वातिनक्षत्रेजातस्य भाग्यलक्ष्मीनाम्याः पूर्वाषाढानक्षत्रेजातस्य शालिनीनाम्याः श्रवणानक्षत्रेजातायाः सिद्धलिङ्गेशनामधेयस्य विशाखानक्षत्रे तुलाराशोजातस्य मंजुनाथनामधेयस्य उत्तराफल्गुनी नक्षत्रेजातस्य सुनन्दानाम्याः रोहिणीनक्षत्रे वृषभराशोजातायाः केशवमूर्तिनामधेयस्य बृहन्नक्षत्रेजातायाः योगेश्वरीनाम्याः मूलानक्षत्रे धनुराशोजातायाः उमेशनामधेयस्य कृत्तिकानक्षत्रेजातायाः बसवराजनामधेयस्य मूलानक्षत्रे धनुराशोजातायाः प्रीतिनाम्याः उत्तराफल्गुनी नक्षत्रेजातायाः दीपिका चलकीनामधेयस्य भरणीनक्षत्रे मेषराशोजातायाः धनञ्जयनामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशोजातस्य शैलेश कुमारनामधेयस्य आर्द्रानक्षत्रेजातस्य योगेशनामधेयस्य मूलानक्षत्रेजातस्य महादेव ज्योतिर्भयोडेनामधेयस्य रेवतीनक्षत्रे वीरराशोजातस्य चम्पकानाम्याः अश्विनक्षत्रे मेषराशोजातस्य सन्तोषकुमारनामधेयस्य मूलानक्षत्रे धनुराशोजातस्य हरीशनामधेयस्य मूलानक्षत्रे धनुराशोजातस्य
श्रीनिधीनाम्न्याः रेवती नक्षत्रे मीनराशिनाथस्य रेवती चित्तूर् नामधेयस्य रेवती नक्षत्रे जातस्य चेतन योगी नामधेयस्य श्रीनक्षत्रे मिथुनाशिनाथस्य चन्द्रकलानाम्न्याः रेवती नक्षत्रे मीनराशिनाथस्य चेतन नामधेयस्य कृत्तिका नक्षत्रे जातस्य सन्तोष नामधेयस्य अनुराधा नक्षत्रे श्रीनाशिनाथस्य ऋषीनाम्न्याः उत्तराषाढा नक्षत्रे जातस्य ऋषिकानाम्न्याः चित्ता नक्षत्रे जातस्य मंजुनाथ बाबू नामधेयस्य मघा नक्षत्रे सिंहराशिनाथस्य जगदीश नामधेयस्य गिरीश नामधेयस्य शतभिषा नक्षत्रे कुम्भराशिनाथस्य मुनेगौड नामधेयस्य मघा नक्षत्रे सिंहराशिनाथस्य मंजुला नाम्न्याः चित्ता नक्षत्रे तुलाराशिनाथस्य सतीश कलाल नामधेयस्य नक्षत्रे मिथुनाशिनाथस्य मल्लिकार्जुन शेट्टी नामधेयस्य पूर्वाषाढा नक्षत्रे जातस्य महान्तेश नामधेयस्य ज्येष्ठा नक्षत्रे श्रीगणाशिनाथस्य मंजुनाथ नामधेयस्य मघा नक्षत्रे सिंहराशिनाथस्य गिरीश चंद्रशेखर नामधेयस्य गिरीश चंद्र नामधेयस्य धनिष्ठा नक्षत्रे जातस्य हर्षिता नाम्न्याः पुष्या नक्षत्रे जातायाः लेहन पटेल नामधेयस्य श्री नक्षत्रे जातस्य मधु नाम्न्याः भरणी नक्षत्रे जातस्य नितिन नामधेयस्य आस्था नक्षत्रे जातस्य प्रकाश श्री नामधेयस्य भरणी नक्षत्रे जातस्य विष्णवी नाम्न्याः चित्ता नक्षत्रे जातायाः रामे गौड नामधेयस्य श्री नक्षत्रे जातस्य विराज मणिसनखाई नामधेयस्य रोहिणी नक्षत्रे जातस्य शंकरमूर्ति नामधेयस्य रेवती नक्षत्रे जातस्य अमर नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य देवराज नामधेयस्य अश्विनी नक्षत्रे मेषराशो जातस्य जीवरत्ना नामधेयस्य मेघनाथ नामधेयस्य श्रवणानक्षत्रे मकरराशो जातस्य विनय नामधेयस्य रोहिणी नक्षत्रे जातस्य सूरि पापण्ड नामधेयस्य हस्ता नक्षत्रे जातस्य कल्लनगौड अश्विनी आद्यानाम्न्याः अश्विनी नक्षत्रे मेषराशो जातस्य प्रदीप नामधेयस्य चित्ता नक्षत्रे जातस्य मंजुनाथ नामधेयस्य चित्ता नक्षत्रे तुलाराशो जातस्य हरीश नामधेयस्य मघा नक्षत्रे सिंहराशो जातस्य यतीश नामधेयस्य ज्येष्ठा नक्षत्रे श्रीगणाशो जातस्य रत्तप्पा नामधेयस्य चित्ता नक्षत्रे तुलाराशो जातस्य रवीर नामधेयस्य अनुराधा नक्षत्रे श्रीगणाशो जातस्य सुमा नाम्न्याः श्रिया नक्षत्रे जातायाः विश्वनाथ नामधेयस्य रोहिणी नक्षत्रे जातायाः हरिका प्रसाद नामधेयस्य पुनर्वसो नक्षत्रे मिथुनराशो जातायाः हरीश नामधेयस्य गिरीश नामधेयस्य निष्ठा नक्षत्रे जातस्य चिरंत नामधेयस्य रेवती नक्षत्रे मीनराशो जातस्य विवेकानंद नामधेयस्य उत्तराहुल्कुनी नक्षत्रे जातस्य यल्लप्प नामधेयस्य पुष्या नक्षत्रे कर्काटकराशो जातस्य हरीश नामधेयस्य मृगना नक्षत्रे जातस्य नवीन नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशो जातस्य पवन नामधेयस्य कृत्तिका नक्षत्रे जातस्य योजित नामधेयस्य मूला नक्षत्रे धनुराशो जातस्य शशिकांत सौर्य नामधेयस्य रेवती नक्षत्रे मीनराशो जातस्य रमेश गंगप्प गुरभेट नामधेयस्य अश्लेषा नक्षत्रे जातस्य अमरेश नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य पवित्रा नाम्न्याः उत्तराषाढा नक्षत्रे जातायाः संतोष संदीप विजयनाथ रामचंद्र नामधेयस्य पुष्या नक्षत्रे कर्काटकराशो जातस्य वेंकटेश नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य लोकेश नामधेयस्य पुष्या नक्षत्रे जातस्य सुमा कडकोळ नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य तेजमूर्ति नाम्न्याः विशाखा नक्षत्रे जातस्य प्रियांका नाम्न्याः उत्तराफल्गुनी नक्षत्रे जातायाः दीपिका नाम्न्याः उत्तराषाढा नक्षत्रे जातायाः पूजा उदय कुमार नामधेयस्य भरणी नक्षत्रे मेषराशो जातस्य वेंकटेश नामधेयस्य उदय नक्षत्रे जातस्य माळप्प वीरप्प पूजारि नामधेयस्य मघा नक्षत्रे जातस्य गिरिजा नाम्न्याः धनिष्ठा नक्षत्रे जातस्य मल्लिकार्जुन नामधेयस्य रोहिणी नक्षत्रे वृषभराशो जातस्य शशिकुमार नामधेयस्य पूर्वाषाढा नक्षत्रे जातस्य विजयगौड नामधेयस्य पूर्वाषाढा नक्षत्रे जातस्य वृषा नाम्न्याः रोहिणी नक्षत्रे जातस्य अंजलीर्णप्प नामधेयस्य भरणी नक्षत्रे जातस्य गानवीनाम्न्याः धनिष्ठा नक्षत्रे जातस्य नामधेयस्य आर्द्रा नक्षत्रे जातस्य मंजुनाथ नामधेयस्य स्वाति नक्षत्रे जातस्य मल्लिकार्जुन नामधेयस्य मघा नक्षत्रे सिंहराशो जातस्य गीतानाम्न्याः प्रदे नक्षत्रे मेषराशो जातस्य ऋषीनाम्न्याः उत्तराभाद्रा नक्षत्रे जातस्य केशवमूर्ति नामधेयस्य मृगो नक्षत्रे जातस्य रविकुमार नामधेयस्य रोहिणी नक्षत्रे वृषभराशो जातस्य अमित पोतेदार नामधेयस्य रोहिणी नक्षत्रे जातस्य नेत्रानंद नामधेयस्य रोहिणी नक्षत्रे वृषभराशो जातस्य चन्न केशव नामधेयस्य रेवती नक्षत्रे मीनराशो जातस्य रोहित नामधेयस्य स्वाति नक्षत्रे तुलाराशो जातस्य पृथ्वीराज नामधेयस्य अश्विनी नक्षत्रे जातस्य शिवकुमार नामधेयस्य शिवकुमार नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य केशव सुब्राय मेस्नामधेयस्य नक्षत्रे मिथुनाशो जातस्य महेन्द्र केसी नामधेयस्य मघा नक्षत्रे जातस्य जगदीश नामधेयस्य गोविंदगौड नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य सिद्धलिंगय्य नामधेयस्य श्री नक्षत्रे जातस्य शशिधर आराध्य नामधेयस्य शरत् आराध्य नामधेयस्य श्रवणा नक्षत्रे जातस्य इंदिरा यादव नामधेयस्य अश्विनी नक्षत्रे जातस्य किशन भंडारी नामधेयस्य विशाखा नक्षत्रे तुलाराशो जातस्य विघ्नेश नामधेयस्य मूला नक्षत्रे धनुराशो जातस्य रेणुका राजकुमार नामधेयस्य आश्लेषा नक्षत्रे कर्काटकराशो जातस्य किरण नामधेयस्य श्रवणा नक्षत्रे मकरराशो जातस्य काशप्प मडिवाळर नामधेयस्य आर्द्रा नक्षत्रे मिथुनराशो जातस्य राजेश वी नामधेयस्य स्वाति नक्षत्रे तुलाराशो जातस्य सुशीला नाम्न्याः शतभिषा नक्षत्रे कुम्भराशो जातायाः
यशिकानाम्याः मूलानक्षत्रे धृतराशो जाताजाः अरुणानाम्याः अश्विनक्षत्रे वेशनाशो जातस्य वेङ्कटेशनामधेयस्य रोहिणी नक्षत्रे वृषभनाशो जातस्य भव्यानाम्याः पुराफल्गुनी नक्षत्रे जाताजाः विष्णवी बसवराज मडिवाळनामधेयस्य पुनसो नक्षत्रे मिथुननाशो जातस्य शरत्नामधेयस्य हस्तनक्षत्रे कन्यानाशो जातस्य डिम्पन् गौडनामधेयस्य पुराफल्गुनी नक्षत्रे जातस्य चन्द्रशेखरनामधेयस्य रेवती नक्षत्रे मिथुननाशो जातस्य शिवानन्द व्यालाळनामधेयस्य अश्विनी नक्षत्रे मेषराशो जातस्य जयरामनामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशो जातस्य सर्वोत्तमनामधेयस्य कृत्तिकानक्षत्रे जातस्य नागराजनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशो जातस्य चलवराजनामधेयस्य रेवतीनक्षत्रे वीरनाशो जातस्य लोकेश आर गौडनामधेयस्य अश्विनी नक्षत्रे मेषराशो जातस्य नवीननामधेयस्य अनुराधानक्षत्रे वृश्चिकराशो जातस्य जनार्दन कंचलनामधेयस्य मघानक्षत्रे जातस्य रूपानाम्याः स्वातिनक्षत्रे जाताजाः हनुमन्तरायनामधेयस्य वृषभनक्षत्रे जातस्य पोतेदारनामधेयस्य अनुराधानक्षत्रे जातस्य लिङ्गे गौडनामधेयस्य अश्विनी नक्षत्रे जातस्य रुद्रमुनि बङ्कप्पकरगोडिनामधेयस्य चित्तानक्षत्रे जातस्य नागमुल्लुनामधेयस्य भरणीनक्षत्रे जातस्य किरणकुमारनामधेयस्य अर्धनानक्षत्रे जातस्य महेशनामधेयस्य वृषभनक्षत्रे जातस्य श्रीधरनामधेयस्य विशाखानक्षत्रे जातस्य महाबलेश्वरनामधेयस्य श्रवणनक्षत्रे जातस्य कविता चन्द्रशेखरनामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशो जातस्य बालाजीनामधेयस्य पुष्यानक्षत्रे कर्काटकनाशो जातस्य रघुनामधेयस्य पूर्वाषाढानक्षत्रे जातस्य ईरप्पवीराधारनामधेयस्य रोहिणीनक्षत्रे जातस्य चिन्तन्नामधेयस्य रेवतीनक्षत्रे मीननाशो जातस्य पुष्या यशोदानाम्याः अनुराधानक्षत्रे वृश्चिकराशो जातस्य जगदीश आचार्यनामधेयस्य उत्तराषाढानक्षत्रे जातस्य राघवेन्द्र शर्मणः अनुराधानक्षत्रे वृश्चिकराशो जातस्य मंजू मुगवीरनामधेयस्य मघानक्षत्रे सिंहनाशो जातस्य आञ्जनेयनामधेयस्य कृत्तिकानक्षत्रे वृषभनाशो जातस्य सुजाता बसवराजनामधेयस्य शतविधानक्षत्रे कुम्भनाशो जातस्य सुमङ्गलानाम्याः श्रवणानक्षत्रे मकरनाशो जाताजाः सुरेशनामधेयस्य आर्द्रानक्षत्रे मिथुननाशो जातस्य महेश केवीनामधेयस्य स्वातिनक्षत्रे तुलानाशो जातस्य महेशनामधेयस्य स्वातिनक्षत्रे तुलानाशो जातस्य आरतीनाम्याः शतभिषानक्षत्रे कुम्भनाशो जाताजाः सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्य अभय आजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं सर्वेषाम् आस्तिकभक्तमहाजराणां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुषुप्ति अवस्थासु मनोवाक्कायकर्मेन्द्रिय ज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्ताजाः शरणागताजाः प्रपराजिताजाः संसर्गनिमित्तानाम् असत्प्रतिग्रहवक्षच्छेदधान्यरौप्यवरुस्तेज शूद्रप्रेष्यत्व अन्त्यहीनसख्यसुतत्यागदारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्वनिष्ठुरभाषण क्षेत्रहरणादि आतताजित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्वविघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादिनिषिद्धभक्षनिमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि अकरणनिमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां सङ्कलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जागृतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं दमानां दमविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपरोधनार्थं महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मकश्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमान समस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाणकर्मणः अतिशयफलसिद्ध्यर्थं परेः कृतक्रियमाण करिष्यमाण सकल मन्त्रतन्त्रयन्त्रौषधविषचूर्णप्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनित तापत्रयनिवृत्त्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्र धनधान्य तेजो लक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थं श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव वक्षोत्सवमासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्री बसवेश्वरस्य पूर्णानुग्रह पूर्णप्रसारसिद्ध्यर्थं श्री परमेश्वर प्रीत्यर्थम अतिरुद्र महायाग महाप्रायश्चित्तमंगल शिवाराधनं च अक्षरकोटि जपयज्ञाराधनं कर्म करिष्ये आचार्य द्वारा कारयिष्ये ओम इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्था मदानिषगं श्रीरद्विश्वे देवास्वोक्तवाचः पृथिवीमातर्वामाहिकम्
श्रीर्मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुवदिष्यामि मधुमतीन् देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं वा देवा अवन्तु शोभायै पितरोर्वदन्तु ॐ शान्तिः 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 हरिः ॐ